नमस्कारः प्रियदर्शकाः, भवतां समेषां संस्कृतज्ञानोत्कण्ठां यथाशक्यं पूरयितुं पुनरेकदा उपस्थिताः वयं वार्तावल्याः नूतनाङ्केन समम्। अहमस्मि ऋचा। अहं च अस्मि ज्योतिः। ज्ञानरसलसितायाः वार्तावल्याः अद्यतनसंस्करणे आकर्षणविषयाः सन्ति डाक्टर् भीमराव अम्बेड्कर विषयकं वृत्तमेकम्, नहि त्वं मां प्रभागान्तर्गतं बलराजसाहनी इत्याख्यं चरित्राभिनेतारम् अधिकृत्य स्मृतिचिन्तनं, तथा च नियमितं च अस्मदीयं सरलसंस्कृतशिक्षणं। ज्योतिः, वार्तावली माध्यमेन न केवलं भारते एव अपि तु विदेशेष्वपि संस्कृतानुरागिणः सारल्येन संस्कृतभाषां पठन्ति अवगच्छन्ति च। उचितमेतत्। वस्तुतः विद्यावतां कृते कः खलु विदेशः? योग्य पुरुषों के लिए कोई भी कार्य कठिन नहीं होता, उद्योगी मनुष्यों के लिए कोई स्थान दूर नहीं होता, विद्वानों के लिए कोई देश विदेश नहीं होता, और प्रिय वचन बोलने वालों के लिए कोई व्यक्ति पराया नहीं होता। No work is too difficult for the virtuous. No place is too distant for the hardworking. No place is foreign to the wise. And no one remains stranger to those who speak with love. ज्योति, सुभाषिते अस्मिन् चतुर्विधाः गुणाः विशदीकृताः। सामर्थ्यं स्यात्, उद्यमशीलता स्यात्, विद्यार्जनं स्यात्, ततश्चाप्यधिकं प्रियवादित्वम् अपि स्यात्। इमे चैव गुणाः जगति यत्र तत्र सम्पद्यमानेषु घटनाक्रमेषु स्फुटीभवन्ति। प्रधानमंत्री श्री नरेन्द्र मोदी चतुश्चत्वारिंशे राष्ट्रीय राजमार्गे एशिया क्षेत्रस्य दीर्घतम भूविवरस्य शुभारंभं कृतवान्। अनन्तरं उधमपुरे एकां जनसभां सम्बोधयन् प्राक्तन प्रधानमन्त्रिणः अटल बिहारी वाजपेयिनः मूलमन्त्रं स्मारयन् व्याहरत् यद् वयं जम्मू कश्मीरं विकासस्य नूतनोच्चतां प्रति नेष्यामः। प्रधानमन्त्रिणा झारखण्ड राज्याय प्रायः 4,000 कोटि रूप्यकात्मिकायाः परियोजनायाः उपहारः प्रदत्तः। अनन्तरं जनसभां सम्बोधयन् तेन व्याहृतं यत् भ्रष्टाचारः मनागपि नैव सहिष्यते। तिब्बती आध्यात्मिक नेता दलाई लामा अरुणाचल प्रदेशस्य तवांग मठे सोत्साहं सत्कृतः। तेनोदीरितं यद् असौ भारतस्य शान्ति भ्रातृत्व भाव सद्भावानां संस्कृत्या भूरि प्रभावितोऽस्ति। दलाई लामा वर्यस्य अरुणाचल प्रदेश यात्राम् अभिलक्ष्य चीनेन आपत्ति प्रकटिता, भारतेन च इयं प्रत्याख्याता। बांग्लादेशीय प्रधानमन्त्रिणा शेख हसीनायाः भारत यात्रावधौ उभयोः देशयोर्मध्ये शिष्टमण्डलस्तरीयं सम्भाषणं सञ्जातम्। 22 महत्वपूर्णाः सन्धयश्च हस्ताक्षरिताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना शेख हसीनया च संयुक्तपत्रकारसम्मेलनं सम्बोधितम्। आतङ्कवादं विरुध्य सम्भूय सम्मुखीकरणस्य आवश्यकता प्रतिपादिता। भारतस्य समृद्धं रिक्थं विकासगाथां च जगतः समक्षम् उपस्थापयितुं विवेकानन्दान्ताराष्ट्रियन्यासेन एकं विशिष्टसम्मेलनम् आयोजितम्। अस्य कार्यक्रमस्य उद्देश्यं न केवलं वैचारिकस्तरे भारतस्य यशोगाथा विश्वाय विज्ञापनीया, अपि तु जगति भारतस्य प्रबलप्रगतिरपि विश्वसमक्षम् उपस्थापनीया। रूसस्य सेंट पीटर्सबर्ग मेट्रोरेलस्थात्रे दुरापादिते भीषण विस्फोटे प्रायः 14 जनाः मृताः, अपरे भूयोऽपि 20 जनाश्च व्रणिताः। प्रधानमन्त्रिणं नरेन्द्रमोदिनं समेत्य जगतः कतिपयैः नेतृभिः घटनेयं भीषं विनिन्दिता। अमेरिकया सीरिया देशे सैन्यशिबिरे आक्रमणं विहितम्। सीरिया द्वारा विहितेन रासायनिक आक्रमणेन प्रायः 80 जनाः मृताः, तदनु च अमेरिकया आक्रमणमेतद् विहितम्। विज्डन क्रिकेटर्स अल्मानैक इति संघटनेन भारतीय क्रिकेट दलनायकः विराट कोहली 16-2000 वर्षार्थं जगतः अग्रगण्य क्रिकेट क्रीडकत्वेन चितः। वीरेन्द्र सहवाग सचिन तेंदुलकरयोः अनन्तरं अनेन सम्मानेन सभाजितः असौ तृतीय भारतीय क्रीडकः वर्तते। हिन्दुस्तानी शास्त्रीय संगीतस्य ख्यातनाम्नी गायिका गानसरस्वती किशोरी आमोणकरः मुम्बय्यां पञ्चत्वं गतः। कलाक्षेत्रे अतुल्य योगदानार्थं 84 वर्षीया किशोरी आमोणकरः पद्मभूषण पद्मविभूषणेति अलङ्करणाभ्यां सभाजिता आसीत्।
ज्योति ही केचन वदन्ति यत् संस्कृतम नाम शनैः शनैरुच्चारणीया भाषा, परन्तु अत्र सवेगं प्रवाही वार्ता ख्यापनं नूनं भ्रान्तिमेनां निर्मूलयति। सत्यमिदं वार्तानां धारा प्रवाह संस्कृतेनापि श्रुतिप्रियः एव लक्ष्यते। काङ्क्षेऽहं भाषायाम् आयत्यां राष्ट्रियभाषापदवीम् आपद्येत। अहो, अपि इयं त्वदीया काङ्क्षा? जानासि, भारतीयसंविधानस्य अग्रणी प्रणेता डॉक्टर भीमराव अम्बेडकरः अपि संस्कृतभाषायै राष्ट्रभाषा प्रतिष्ठां ईहते स्म। कोऽयं संयोगः? अचिरमेव अस्य महापुरुषस्य जयन्ती समापतति। तर्हि दर्शकाः, बाबा साहेब अम्बेडकरस्य जीवनदर्शन विषयकं प्रस्तूयते विवरणमेकम्। भारतरत्नं बाबा साहेब डॉक्टर भीमराव रामजी अम्बेडकरः एकोनविंशे शताब्दे एकनवतितमे वर्षे एप्रिल मासीये चतुर्दशे दिने मध्यप्रदेशे महूनगरे जनिरलभत। स्वाध्यायवृत्तिः लेखनं, वक्तृत्वं, सङ्घटनकौशलं, समाजकार्येषु सक्रियत्वं चासीत् तदीयं स्वभाववैशिष्ट्यम्। तदीयाः लोकतान्त्रिकप्रयासाः साम्प्रतम् अशेषेऽपि विश्वे प्रशस्याः प्रकीर्त्यन्ते। मेधाविकासः खलु मानवीयास्तित्वस्य परमलक्ष्यम् इति आहितविश्वासेन डॉक्टर अम्बेडकरेण समता, स्वतंत्रता, न्याय, बंधुभाव प्रबोधकः धर्म एव यथार्थ धर्मत्वेन प्रख्यापितः। धर्मो मनुजाय कल्पते, न च मनुजः धर्माय, इत्यासीत् तदीया दृढ़ा धारणा। Let us leave aside slogans. Let us leave aside words which frighten people. Let us even make concession to the prejudices of our opponents. बहुभाषा पंडितोसौ समाजोद्धाराय अपि कृतश्रमः आसीत्। संस्कृत भाषायै अप्यासीत् तस्य प्रगाढाभिरुचिः। संविधान रचना प्रसंगे यदापि भाषा विषयः उपस्थाप्यते स्म, डॉक्टर अम्बेडकरः तु संस्कृतमेव राष्ट्रभाषा पदवीम् आपादयितुं सविशेषम् आह्वयति स्म। सांस्कृतिकैतिहासिकदृशा नूनं संस्कृतभाषैव सकलभाषाणां मूलस्रोतः इत्यासीत् तदीया प्रबलधारणा। सर्वासां भाषाणां उपोद्बलकरूपेण, श्रोतृरूपेण कश्चन भाषा विद्यते। एतं विषयम् अम्बेड्कर् महाशयाः जानन्ति। तदर्थं यदा एल् के मैत्रा महोदयैः एषः प्रस्तावः समर्पितः सदसि, यतोहि तस्मिन् समये बहवः जनाः विभिन्नभाषाणां विषये कथयन्ति स्म, तदा मैत्रमहाशयः उक्तवन्तः न, संस्कृतभाषा एव राष्ट्रभाषा भवेत् इति मम प्रस्तावः इति। तदा झटित्येव अम्बेड्कर् महोदयाः, सत्यम्, एषः विषयः समीचीनः, संस्कृतभाषा एव अस्माकं राष्ट्रभाषा भवेदिति तस्य प्रस्तावस्य समर्थनं कृतवन्तः सम्यक् रूपेण। भारतीयसंविधानस्रष्टा डॉक्टर अम्बेडकरः आधुनिकभारतस्य जनकः अभिधीयते। समत्वबन्धुत्वस्वातन्त्र्याणां मूलभावाभिभूतं भारतीयसंविधानं महिलाभ्यः, समाजस्य च शोषितवञ्चितोपेक्षितवर्गेभ्यः प्रगत्यै विशेषावसरान् उपपादयति। प्रत्येकमपि जनाय मताधिकारदानार्थं कृतप्रयत्नस्य डॉक्टर अम्बेडकरस्य लोकतान्त्रिकसिद्धान्तान् एव आश्रित्य समाजस्य पददलितोपि वर्गः शासनधुरम् उपगन्तुं क्षमते इति तु नूनं तदीयः विजय एव। राष्ट्रकृते तदीयम् असाधारणयोगदानम् अभिलक्ष्य भारतप्रशासनेन 90-29 शततमे वर्षे डॉक्टर भीमराव अम्बेडकरः मरणोत्तरं भारतरत्नम् इति अलङ्करेण बहुमानितः। अभिनवभारतस्य निर्मितौ डॉक्टर अम्बेडकरस्य अतुल्यमवदानं नूनमभूतपूर्वम्। भारतीय गणतन्त्रस्य संविधान निर्माता एषः महापुरुषः विविध विद्या पारंगत सन् संस्कृतस्यापि प्रकाण्ड विद्वान् आसीत्। मन्ये संस्कृतस्यैव गौरव गीतिरेषा। ऋचे, इदमेव संस्कृतस्य माधुर्यं, सारल्यं चापि अत्रैव निहितमस्ति। पश्यतावत्। नमस्कारः।
अद्य पुनः संस्कृत शिक्षण कक्षायां भवतां भवतीनां च हार्दं स्वागतम्। आदौ पुनरावृत्तिः। त्वमेव माता च पिता त्वमेव, त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, सखा त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। अस्मिन् श्लोके त्वम् एव, त्वमेव, त्वम् एव, बन्धुश्च, बन्धुश्च, बन्धुः च, बन्धुः च अत्र विसर्गसन्धि, अत्र यथा नमस्ते, नमः ते, यदा पूर्वपदान्तस्य अन्ते विसर्गः भवति उत्तरपदस्य आरम्भे तकारा भवति, थकारा भवति, सकारा भवति, तदा विसर्गस्य स भवति, तदा विसर्गस्य स भवति। यथा नमस्ते, एवमेव नमस्तस्य, शिरस्त्राणं, किमस्ति शिरस्त्राणं, शिरस्त्राणं, येन शिरस्त्रायते, हेल्मेट् इति, शिरस्त्राणं, मनस्तापः, मनस्तापः, किमस्ति मनस्तापः। एवमेव यथा बन्धुश्च, त्वमेव बन्धुश्च, त्वमेव बन्धुश्च, यदा पूर्वपदस्य अन्ते विसर्गः भवति उत्तरपदस्य आरम्भे च छ तालव्यशकारश्च भवति तदा विसर्गस्य कृते श भवति, बन्धुश्च, किमस्ति बन्धुश्च। यथा तपश्चर्या, तपश्चर्या इति तपश्चर्या, तालव्यश, किमस्ति तालव्यश। धर्मः च, किमस्ति धर्मश्च, अर्थश्च, किमस्ति अर्थश्च, निश्चलः, निश्चलः। एवमेव यदा निश्चलः, किं भवति निश्चलः, यदा पूर्वपदस्य अन्ते विसर्गः भवति उत्तरपदस्य प्रारम्भे टकारः, ठकारः, मूर्धन्यषकारश्च भवति तदा विसर्गस्य कृते श भवति। यदा धनुष्टङ्कारः, धनुष्, गजषष्ठः, गजषष्ठः, षष्ठः गज, षष्ठः गज, यदा पदान्ते क च ट त प भवति उत्तरपदस्य आरम्भे कोऽपि वर्णः भवति तदा पदान्तस्य क च ट त प वर्णस्य कृते तस्य एव वर्गस्य तृतीय अक्षरः भवति। यथा जगत् ईशः, किमस्ति जगदीशः, किं भवति जगदीशः, अच्च दिगम्बरः, दिक् अम्बरः, किं भवति दिगम्बरः, नाम भवति तत्र शङ्करस्य नाम वर्तते, कस्य नाम वर्तते शङ्करस्य नाम दिगम्बरः। वागर्थः, किमस्ति एवमेव वागीशः, वाक् ईशः। एवं सत् आचारः, सदाचारः, सदाचारस्य पालनं कुर्मः। चिदानन्दः, चिदानन्दस्वरूपः ईश्वरः। महद्दानं, महद्दानं, किमस्ति महत् दानं, चित्रूपं, चिद्रूपं, वाग्दानं, वाग्दानम्, एषः योग इन्द्रः। तत्र कः सन्धिः, गुणसन्धिः, योगेन्द्रः, योगेन्द्रः, योगेन्द्रः इति गुणसन्धिः। सम्प्रति एकं गीतं, पृथिवीजननी हसुताश्च वयं, मनुजा सुहृदा भुवि सन्ति समा, न करोतु घृणां न च योधयतु, वसुधैव कुटुम्बकमस्ति सखे, वसुधैव कुटुम्बकमस्ति सखे, वसुधैव कुटुम्बकमस्ति सखे, वसुधैव कुटुम्बकमस्ति सखे, वसुधैव कुटुम्बकमस्ति सखे। प्रकृतिश्च समा विकृतिश्च समा, प्रकृतिश्च समा विकृतिश्च समा, प्रकृतिश्च समा विकृतिश्च समा, प्रकृतिश्च समा विकृतिश्च समा, हसनं च समं गमनं च समं, हसनं च समं गमनं च समं, वचनं च समं वसनं च समं, वचनं च समं वसनं च समं, वसुधैव कुटुम्बकमस्ति सखे, वसुधैव कुटुम्बकमस्ति सखे, वसुधैव कुटुम्बकमस्ति सखे, वसुधैव कुटुम्बकमस्ति सखे, वसुधैव कुटुम्बकमस्ति सखे। धन्यवादः। साम्प्रतं सम्पन्ना इयं कक्षा, आगामि सप्ताहे पुनः मेलिष्यामः, तावत्पर्यन्तं नमस्कारः, नमस्कारः।
ज्योतिः अस्मिन्नेव च कुटुम्बे चतुषष्टिः कलानाम् आविष्कारोऽपि मनोरञ्जकः प्रतीयते। तत्र च नृत्य नाट्य संगीत चित्रकलाः वर्चस्वं भजन्ते। नाट्यम् उतवा अभिनयः कलारूपेण पञ्चमवेदस्य प्रतिष्ठाम् आवहति। दर्शकाः इयमेव च अभिनयकला सर्वात्मना उपासिता आसीत् लब्धप्रतिष्ठेन अभिनेत्रा बलराजसहनिना। नानाविधभूमिकासु अन्तः प्रविश्य ताः एव सजीवताम् आपादिताः अमुना सिद्धहस्तेन अभिनेत्रा। चरित्राभिनेत्रीणां गणना प्रसंगे नूनं कनिष्ठिकामेव अधिष्ठितः एषः अभिनयपटु बलराज सहनी नूनं वर्णनातीतः। युधिष्ठिर साहनी यशो विग्रहवान अभिनेता साहित्यकारश्च असौ एव बलराज साहनीति नाम्ना लोके प्रसिद्धिं गतः। स्वीयाम् उदात्ताम् अभिनय प्रतिभाम् अवलम्ब्य अमुना एकैकापि भूमिका मन्ये मूर्त रूपतामेव अपद्यते स्म। विविध भावाविष्कार प्रवीणः कुशलाभिनय समर्थोऽयम् अभिनेता चलचित्रोद्योगे यथार्थतः एव बलराजः सिद्धः। स्वीय प्रतिभा प्रभया चलचित्रानुरागिणां मनोराज्यानां अधिशास्ता बलराज साहनी। औरों का भी हक है मुझ पर कमला, इंसान प्यार के रिश्तों में बंधा हुआ है। सबसे बड़ा रिश्ता मेरा है, जन्म जन्म का। मैं तुम्हारी पत्नी हूँ। मैं तुम्हारा पति जरूर हूँ, लेकिन राधा का भाई भी हूँ। प्रबुद्ध चलचित्रकारेषु परिगणितः बलराज साहनी स्वकीयाम् अभिनयाकांक्षां पूरयितुम् इप्टा इति भारतीय जननाट्यसङ्घे प्रवेशम् अधिगतवान्। रङ्गमञ्च माध्यमेन च कलाजीवनम् आरब्धवान्। धरती के लाल चलचित्राच्च तेन अभिनेत्री रूपेण कार्यम् आरब्धम्। सोचा था तुम्हें अपनी दुनिया की एक झलक दिखाएं, लेकिन शायद तुम इसी दुनिया की आधी हो चुकी हो। मेरी दुनिया में तुम्हारे लिए कुछ भी नहीं है। प्रमुख प्रवाही अभिनेत्रीभ्यो सर्वथा भिन्नः बलराजः खलु जनमानसप्रिय नायकत्वेन प्रतिष्ठितः आसीत्। बागपन साथियों अब तुम्हारे हवाले वतन साथियों। अब के अगर फसल अच्छी हो गई तो नथुराम सोनार से तेरी वो पायल की जोड़ी छुड़ा लूं। कस्यांचिदपि भूमिकायां पूर्णतः तादात्म्यं हि बलराजस्य वैशिष्ट्यम् आसीत्। जमीन चले जाने पर ही तो किसान का सत्यानाश हो जाता है हजूर। ये मजाल। 2 बीघा जमीन चलचित्रे अपहृत भूखण्डवतः शंभू नामधेयस्य रिक्षा चालकस्य भूमिकायां अभिनयतः बलराजस्य कारुण्य वैक्लव्याभिव्यक्तिम् अवेक्ष्य चलचित्रानुरागिणः नितान्त व्याकुलताम् अनुभवन्ति स्म। धरती कहे पुकार के बीज बिछा ले प्यार के, मौसम बीता जाए मौसम बीता जाए। काबुलीवाला, वक्त, दो रास्ते, एक फूल दो माली, गर्म हवा समेषु संवेदनशील चलचित्रेषु बलराज साहनिनः अभिनय क्षमता पराकोटिकी लक्षिता। तुझे सूरज कहूं या चंदा, तुझे दीप कहूं या तारा, मेरा नाम करेगा रोशन जग में मेरा राज दुलारा। भावोत्कटाभिनयस्य प्रतिमूर्तिरिव प्रख्यायते बलराजः साहनी। समीचीनः एव लोकानाम् अनुभवः, स्वाभाविकता सरलता च सदैव चिरव्यापिन्यौ भवतः। एतेन च गुणद्वयेन समलङ्कृतः विनयशीलोऽयं बलराज साहनी नाधुनापि न च कदाचिदपि लोकेषु विस्मृतिपथमेष्यति।
ऐ मेरे जोहरज भी तुझे मालूम नहीं तू अभी तक है हसी और मैं जवान तुझ पे कुर्बान मेरी जान नहीं ऋचे बलराज साहनीनः अभिनय काले तु अस्मदीयं चलचित्र जगत् उत्तमोत्तम संगीत रचनानां कृतेपि सुविख्यातम् आसीत्। अतश्चैव तत्कालीन गीतानां रसमाधुरी इदानीमपि अविच्छिन्ना एव अनुभूयते। तदानीन्तने एव काले अन्यतमः संगीतकारः आसीत् जयदेवः। पुराकालिक कवि जयदेव इव अयमपि जयदेवः लोकेषु भावमधुर संगीत रचनार्थं लोकप्रियताम् अगात्। अलमति विस्तरेण दर्शकाः अस्यैव संगीतकारस्य जयदेवस्य सांगीतिक कृतिरेका या हि साहिर लुधियानवी कविना शब्दालंकृता अस्ति। साम्प्रतम् अस्ति अस्मदीयं स्पर्धा गीतम्। अभी न जाओ छोड़ कर के दिल अभी भरा नहीं अभी न जाओ छोड़ कर के दिल अभी भरा नहीं अभी अभी तो आई हो अभी अभी तो अभी अभी तो आई हो बहार बन के खाई हो हवा जरा महक तो ले नजर जरा बहक तो ले ये शाम गल तो ले जरा। अस्य गीतस्य गीयतानुकूलः मौलिकानुवादः भवद्भिः शीघ्रातिशीघ्रं प्रेषणीयः। गतिते च सप्ताहे वार्तावल्यै कतिपय प्रतिक्रियाः अस्माभिः अधिगताः। जितेन्द्र पाण्डेयः सन्देशमाध्यमेन सूचयति अधुना वार्तावली कार्यक्रमः अस्माकं देशस्य अतिसम्यक् दूरदर्शन कार्यक्रमः अस्ति। धन्यवादः महोदय। गुजरात राज्यात् जगदीशः दृश्याङ्कित सन्देशम् अर्थात् वीडियो सन्देशं प्रेषयति। नमो नमः। अहं गुजराततः। मम नाम जगदीश डाथी। अहं वार्तावली कार्यक्रमस्य नियमित दर्शकः अस्मि। प्रतिसप्ताहे अहं वार्तावलीं पश्यामि। वार्तावल्याः सर्वप्रभागेषु खेलक्रमे शिक्षणं मह्यम् अतीव रोचते। खेलक्रमे शिक्षणम् अतीव शोभनम् अस्ति। तथा गतसप्ताहे युवराजेन द्वारा श्रूयतां भो कथामन्तर्गत पञ्चतन्त्रस्य मूर्खगदर्भः कथा अतीव शोभनम् आसीत्। धन्यवाद। अपरः अप्येकः दृश्याङ्कित सन्देशः अहं मीमांसा। अहं वार्तावल्याः नियमितदर्शिका अस्मि। मह्यं क्रीडाद्वारा संस्कृतपाठनम् अतीव रोचते। अनन्तरम् आधुनिकगीतानां संस्कृतेन अनुवादः अपि बहु सम्यक् भवति। दर्शकाः भवद्भिः सह अस्मदीयसंवादः न कदापि विरमेत इति कामयामो वयम्। परन्तु कालमर्यादा बाधयति अस्मान्। प्रयाणवेला आपन्ना अस्ति अस्मदीया। अचिरमेव अस्माभिः सर्वैः आमानितं रामनवमी पर्व तमेव प्रसङ्गमुपलक्ष्य प्रस्तुतिरेका उपस्थाप्यते अत्र भवताम् आमोदनाय। इयं चास्ति संस्कृतानुरागिण्या ब्रिटेन वासिन्या गैब्रियाला वर्यया निष्पादिता। आसेवन्तां प्रस्तुतिम् एनाम् नमो नमः। रामो राजमणि सदा विजयते रामं रमेशं भजे रामेण विहता निशाचर चमु रामाय तस्मै नमः। रामानास्ति परायणं परतरम् रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुदर। रामो राजमणिः सदा विजयते रामं रमेशं भजे